विनायक अष्टोत्तरशतनामावलि ॐ विनायकाय नमः ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः श्रीगणेशाय नमः ॐ स्कन्दाग्रजाय नमः ॐ अध्यक्षाय नमः ॐ द्विजप्रियाय नमः ॐ गजाननाय नमः ॐ गणाध्यक्षाय नमः शिवप्रियाय नमः ॐ शीघ्रकारिणे नमः ॐ शाश्वताय नमः ॐ विष्णुप्रियाय नमः भक्तजीविताय नमः ॐ जितमन्मथाय नमः ॐ द्वैमातुराय नमः ॐ द्विमुखाय नमः मुखाय नमः ॐ सुमुखाय नमः ॐ सुप्रदीपाय नमः ॐ सुखनिधये धिक्षाय नमः ॐ सुरारिज्ञाय नमः ॐ महागणपतये नमः कर्णाय नमः ॐ हयग्रीवाय नमः ॐ महोदराय नमः ॐ महोत्कटाय नमः नमः ॐ मङ्गलस्वरूपाय नमः ॐ प्रमथाय नमः ॐ प्रथमाय नमः ॐ प्रज्ञा विघ्नकर्त्रे नमः ॐ विघ्नहन्त्रे नमः ॐ विश्वनेत्रे नमः ॐ विराट्पतये नमः ॐ श्रीपतये नमः ितवत्सलाय नमः ॐ बलाय नमः ॐ बलोदित्ताय नमः ॐ भवात्मजा पुराणपुरुषाय नमः ॐ पूष्णे नमः ॐ पुष्करोक्षिप्तवारिने नमः ॐ अग्रगामिने नमः ॐ अग्रगण्याय नमः ग्रपूजाय नमः ॐ चामीकरप्रभाय नमः ॐ सर्वाय नमः ॐ सर्वो सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः ॐ कुमारगुरवे नमः अक्षोभ्याय नमः ॐ कुञ्जरासुरभञ्जनाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ कान्तिमते नमः मते नमः ॐ कामिने नमः ॐ कपित्थवनप्रियाय नमः ॐ ब्रह्मचारिणे नमः ॐ ब्रह्मविद्याधिपाय नमः ॐ ऐश्वर्यकारणाय यक्षकिन्नरसेविताय नमः ॐ गङ्गासुताय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ नटने नमः ॐ अभीष्टवरदायिने नमः निधये नमः ॐ भावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अव्यक्ताय नमः ॐ अप्राकृतनमः पराक्रमाय नमः सत्यधर्मिणे नमः ॐ सरसाम्बुनिधये नमः ॐ महेशाय नमः ॐ दिव्याङ्गाय नमः ॐ मणिकिङ्किनीमेखलाय नमः ॐ समस्तदेवतामूर्तये नमः ॐ सहिष्णवे नमः ॐ सततोत्थिताय नमः ॐ विघातकारिणे नमः ॐ विश्वकृते नमः ॐ कल्याणगुरवे नमः ॐ उन्मत्तवेशाय नमः अपराजिते नमः ॐ समस्तजगदाधाराय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ आक्रान्तचिदच्चित्प्रभवे नमः ॐ विघ्नेश्वराय नमः ॐ श्री वरसिद्धिविनायकस्वामिने नमः